त्रिदलं त्रिगुणाकारं त्रिनेत्रं च क्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखै बिल्वपत्रैश्च अच्छिद्रैः कोमलैशुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् कन्या महादानं तिलतर्पणकोटयः काञ्चनं तिलदानेन एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासञ्च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं श्रित्य निराहारो महेश्वराः नक्तं तं होष्यामि देवेश एकबिल्वं शिवार्पणम् रामलिङ्गप्रतिष्ठाञ्च वैवाहिककृतं तथा तटाकादि च सन्तानम् एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रञ्च अयुतं शिवपूजनं कृतं नामसहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपेन सर्वाङ्गम् एकबिल्वं शिवार्पणम् सालिग्रामेषु सहस्रेषु विप्रान्नं शतकोटिकम् यज्ञकोटिसहस्रैश्च एकबिल्वं शिवार्पणम् दन्तश्च कोटिदानानि अश्वमेधशतानि च कोटिकन्यामहादानम् एकबिल्वं शिवार्पणम् बिल्वानां दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् सहस्रवेदपाठेषु ब्रह्मस्थानशतेन च अनेकव्रतकोटीनाम् एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः शिवसन्निधौ शिवलोकमवाप्नोति एकबिल्ब्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पटेशिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वं शिवार्पणम् इति बिल्वाष्टकं सम्पूर्णम्